श्री राम जय जय राम, श्री राम जय जय राम। नीलाम्बुज श्यामल कोमलांगं सीता समारोपितवामुभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ओम श्री सीतारामचंद्राभ्यां नमः, उमामहेश्वराभ्यां नमः, श्रीकालमुखी अष्टेश्वर धाम दरकाशीयते नमः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टं मत्सुपूर्णाकुलेक्षणं विखीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वाकस्मलमिदं विस्मे समुपस्थितम् अनारे जुष्टमस्वर्गमकीर्तिकरमर्जुन। क्लैब्यं माश्मगमः पार्थो न तत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुनवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावारिसूदन। गुरून् हत्वा हि महानुभावात् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्भिद्या करतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जीविषामस्ते अवस्थिता प्रमुखे धास्तराष्ट्राः कार्पण्यदोषापहृत्स्वभावः प्रक्ष्यामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः स्यात् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं न हि पश्यामि ममापनुद्यात् शोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावो सपत्नवृद्धं राज्यं सुराणामपि संजय उवाच एवमुक्त्वा श्रीकृशं कुडाकेशः परन्तपो न योत्स्य इति गोविन्द मुक्त्वा तूष्णीं बभूवः। तमुवाच श्रीकेशः प्रसन्निव भारत सेनयोरुभयोर्मध्ये विखीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाससे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैवो न भविष्यामः सर्वे वयमतः परं। देहिनोऽस्मिन् यथा देवे देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो अनित्यास्तांस्तितिच्छस्व भारत। यं हि न व्यथयन्ति ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सो अमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते स्थितः उभयोरपि दृष्टो अन्तस्त्वनयो तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमभ्यस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारत। यैनं वेत्ति हन्तारं यस्यैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते मृते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषा पार्थ कं भगात्यति हन्तिकं। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि
नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो अयम् अदाह्यो अयम् अक्लेशोऽध्यो अशोष्य एव च नित्यः सर्वगतः स्थाणुरचलो अयं सनातनः अव्यक्तो अयमचिन्त्यो अयम् अविकार्यो अयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्युर्धुरं जन्मतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्त्यादीनि भूतानि व्यक्तिमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैव मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्यो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्षे न विकम्पितुमर्हसि धर्म्याद्धिबुद्धात् श्रेयो अन्यच्छत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावितं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मकीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययां संभावितस्य चाकीर्तिं मरणादितिरिच्यते भयाद्रणादुपर्तं मन्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा व्यास्यसि लाघवम् अवाच्यवादांसे बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखसमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्य नैवं पापमवाप्स्यसि एषा ते अभिता सांख्ये बुद्धिर्योगे तु मां शृणु बुद्ध्या युक्तो यथा पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेः कुरु नन्दन बहुशाखा ह्यनन्तास्य बुद्धयो बुद्धयो अव्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्या विपश्चितः वेदवादरता पार्थो नान्यदस्तीति वादिनः कामात्माना स्वर्गपरा जन्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्ये गतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहितचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुणविषया वेदा निस्त्रैगुणो भवार्जुन निर्द्वन्द्वो नित्यसत्वस्थो निर्योगक्षेमवात्मवान् यावानर्थं मुदपाने सर्वथा सम्प्लुतोदके तावन् सर्वेषु भेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूमा ते संगो स्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योगमुच्यते दूरेण ह्यावनं कर्म बुद्धियोगा धनञ्जयः बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहाति हे उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्
यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धि तदा योगमवाप्स्यसि। अर्जुनवाच स्थित प्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितिधीः किं प्रभासेते किमासीत व्रजेत किं। श्री भगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेन स्वनुद्विग्नमनाः सुखेषु विगत स्पृहा वीतराग भय क्रोधा स्थितिर्मुनिरुच्यते। या सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं पुरो अंगानीव सर्वशः इंद्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिर्वर्तन्ते निहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यत्तो ह्यापि कौन्तेय पुरुषस्य विपश्चितः इंद्रियाणि प्रमाथीनि हरन्ते प्रथमं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परः यस्वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसा संगस्तेषुपजायते संगत्संगात् संजायते कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहात् सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैः विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चाप्युक्तस्य भावना न चा भवतः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हृदि प्रज्ञां वायुर्नावमिवाम्भसि। तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। यथया निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान्यः सर्वान् पुमान् चरत निःस्पृहा निर्ममो निरहंकारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य मुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीराम जय जय राम।